ओम परमानंद तोयाब्धौ निमग्न सब मूर्तये सांगो पांग मिदम स्नानम कल्पयाम प्रसीद में इदम सिद्धोदक स्नानीयमों भूर्भुवस्व भगवते श्री सत्यनारायणाय नमः। जनऊ लिअ। गा पा सा द गा ध ग सा ओ से गा मा बस, चुप करू। के ओम दामोदर नमस्ते सु त्राहि मां भवसागरात् ब्रह्म सूत्रम सोत्तरीयम गृहाण सुरसप्तम इमे यज्ञोपवीते बृहस्पति देवते भगवते श्री सत्यनारायणाय नमः। फेर जल लिअ, अर्घा में देखा के नीचा में छोड़ देबै। ओम यज्ञोपवीतांग आचमन्यम ओम भूर्भुवस्व भगवते श्री सत्यनारायणाय नमः। वस्त्र लिअ। ओना करू, जेना कहै कोचिया दियौ ने यौ, बैठा भऽ गेल। मनोरथ करब संतान के भगवान के। ये ओम पीतांबरम शुभम देव सर्व कामार्थ सिद्धये मया निवेदितम भक्त्या गृहाण पुरुषोत्तम इदम पीत वस्त्रम बृहस्पति देवतम ओम भगवती श्री सत्यनारायणाय नमः। दरियौ। जल इदम वस्त्रांग वस्त्रांगम आ वस्त्रांग माचमन्यम ओम भूर्भुवस्व भगवती श्री सत्यनारायणाय नमः। चंदन लगाओ। ओम श्री गंध गंधम दिव्यम गंधार्थम सोमनोहरम विलेपनम पुनश्चैव चंदनम प्रतिजुजताम इदम प्रतिजुजताम इदम श्रीखंड चंदनम भगवती श्री सत्यनारायणाय नमः। तिल लिअ, एक तिला। ओम भूर्भुवस्व भगवती श्री सत्य नारायण नाय नमः। तिल लिअ। ओम नमस्ते तिल। ओम नमस्ते विश्व रूपाय शंख चक्र धराय च पद्म नाभाय देवाय पृथ्वीक पतये नमः। नमो अनंत स्वरूपाय श्री गुणात्म विभाजने एतानि पुष्पाणि ओम भूर्भुवस्व भगवती श्री सत्यनारायणाय नमः। फूलक माला लिअ, फूलक माला लिअ। ओम नाना पुष्प विचित्राभ्याम विचित्राभ्याम हाँ, पुष्पमालां सुशोभनां सुशोभनां प्रयच्छामि च देवेश गृहाण परमेश्वर इदम पुष्पमाल्यम भगवती श्री सत्यनारायणाय नमः। तुलसी पात लिया। ओम पान लगा दियो। ओम हाँ, ओम तुलसीम तुलसीं हेम रूपाम च रत्न रूपाम च मंजरीम भवमुक्त प्रदाम तुभ्य मर्चयामि हरिप्रियाम एतानि सचन्दन तुलसी पत्रम ओम भूर्भुवस्व भगवते श्री सत्यनारायणाय नमः। गुरुभ्यो ओम कांडात ओम दूटा पाँचटा लिअ। ओम कांडात कांडात रोहन्ते पुरुषा पुरुषस्परि एवानो। दुर्गे रतन एतान दुर्गात्रान भगवते नारायणाय नमः। बिल्पत्रयायं बिल्लपत्रमा इदं बिल्लपत्रमा। ओम भूर्भुवस्सुः भगवते श्री सत्यनारायणाय नमः। धूप उसके जो जल लगा। ओम वनस्पति रसोद दिव्यो गन्धाढ्यः सुमनोहर आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। एक धूप। ओम भूर्भुवस्सुः भगवते श्री सत्यनारायणाय नमः। दीप पुष्प दीप। ओम आद्यं च भक्ति संयुक्तम वहनिनाम योजितम मया दीपम विहान देवेश त्रैलोक्य तिमिरापः। एक दीप। ओम भूर्भुवस्सुः भगवते श्री सत्यनारायणाय नमः।